स्वपाको जलपाको भवति मधुपाकोपमगिरा निरातंको रंको विहरति चिरं कोटिकनकैः तवापर्णे कर्णे विशति मनुवर्णे फलमिदं जनः को जानीते जननि जननीयं जपविधौ। आकाशवाण्याः संस्कृत साप्ताहिकीति पत्रिकायाः सर्वेभ्यः श्रोतृजनेभ्यः गुप्तनवरात्र्याः शुभकामनाः। अहमस्मि कार्यक्रमस्य उद्घोषकः पुनीतत्रिपाठी। पुनरेकदा उपस्थितोऽस्मि अस्य कार्यक्रमस्य नूतनाङ्कमादाय यस्य भवन्तः आसप्ताहं यावत् प्रतीक्षारताः भवन्ति। तर्हि आगच्छन्तु कार्यक्रमस्यास्य आरम्भं कुर्मः सुभाषितप्रभागेन यत् समुपस्थापयति मम सहयोगिनी निधि तिवारी। यस्तु संचरते देशान् सेवते यस्तु पंडितान् तस्य विस्तारिता बुद्धिस्तैलबिन्दुरिवाम्भसि। सुमधुरं सारयुतं च सुभाषिताय धन्यवादः निधये। सम्प्रति अग्रे चलामः अस्मदीय सहयोगिनं नरेन्द्र दत्त सेमवालं प्रति, यो हि भक्तियुतं सुमधुरं भावपूर्णं च प्रसङ्गं प्रस्तौति भवतां सर्वेषां कृते। शृणुमस्तावत् नरेन्द्रम्। प्रातः स्मरामि शरदिन्दुकरोज्ज्वलाभाम् सद्रत्नवन्मकरकुण्डलहारभूषाम् दिव्यायुधोर्जितसुनीलसहस्रहस्ताम् रक्तोत्पलाभचरणाम् भवतीं परेशाम्। सम्प्रति समयः अस्ति सप्ताहेऽस्मिन् घटितानां समस्तघटनाक्रमाणां साप्ताहिकी वार्तायाम्, यत् श्रावयति सुषमा कुमारी। प्रशासनेन श्वेतपत्रं संसदि अभिसंस्तुतम्। प्रतिपादितं च यत् 14-द्विसहस्रतमवर्षात् प्राक् सर्वाणि समाह्वानानि आर्थिकप्रबन्धनद्वारा एव दूरीकृतानि। संसदि प्रवर्तमान आगामि वर्षाय च कृते अन्तरिम आय व्यय राशि अभिस्वीकृतः। संसदि आन्ध्रप्रदेश ओडिसायां च अनुसूचित जाति अनुसूचित जनजातीनां च कृते संशोधनार्थं 2 संशोधन आदेश संशोधन विधेयके पारिते। पाकिस्तानदेशे निर्वाचनाय मतदानं सम्पन्नम्। भारतदेशेन बांग्लादेशं पराभूय सेफ अंडर 29 महिला फुटबॉल प्रतिस्पर्धा विजिता। संसदि जल प्रदूषणमालक्ष्य तं रोद्धुं तं नियन्त्रयितुं च संशोधन विधेयकं पारितम्। धन्यवादः सुषमायै। प्रियाः श्रोतारः, भारतीय संस्कृतौ ज्ञानपरम्परायां च पदे पदे मातृदेवो भव, यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवताः सदृशाः नैकाः महिला सम्मानपराः सूक्तयः भरिताः सन्ति। अतः गुप्तनवरात्र्याः पुण्यवेलायाम् अद्यतनीय ज्ञानविज्ञानप्रभागे अपि महिला कवयित्री केन्द्रितो वर्तते। शृण्वन्तु तावत् अस्माकं वरिष्ठसहयोगिनः डॉक्टर युवराजस्य वरिष्ठ महिला संस्कृत कवयित्र्याः आभा झा वर्यायाश्च ज्ञानवर्धिनीम् इमां मन्त्रणाम्। नमो नमः। प्रिय श्रोतारः, अद्यतने साक्षात्कारे अस्माभिः सह अतिथिरूपेण उपस्थिता वर्तते संस्कृत समाराधन तल्लिना संस्कृत विदुषी संस्कृत कवयित्री श्रीयुता आभा झावर्या, या हि दिल्ल्याः सर्वकारीये गार्गीति सर्वोदय विद्यालये संस्कृतं शिक्षयति। असौ भूरि पुरस्कारैः सभाजिता अस्ति।
अपि चासौ संस्कृतस्य विख्याता आधुनिकी कवयित्री चापि वर्तते। महोदय, एतस्मिन् विशिष्ट संस्कृत साप्ताहिकी कार्यक्रमे तत्र भवत्यै आकाशवाणी पक्षतः अकैतवं हार्दं स्वागतं व्याहरामि। बहुशो धन्यवादाः युवराज महोदय। नितरां प्रसन्नास्मि अवसरमिमं प्राप्य। स्वस्ति भवते युवविदुषे अभिनन्दनं च आकाशवाण्याः महत्वपूर्णस्य अस्य उपक्रमस्य कृते। मान्य महोदय, एवं तु भवती संस्कृत अध्यापिका परं भवती सुकवयित्री अस्ति। अहं ज्ञातुमिच्छामि यत् संस्कृत काव्यलेखनं भवत्या कदा प्रभृति कस्यां परिस्थितौ च प्रारब्धमिति, यतोहि संस्कृते कवयित्र्यः न्यूनः एव आलक्ष्यन्ते। सम्यक् पृष्टं भवता। कवितालेखनस्य विषये यदा अहं चिन्तयामि तदा कोऽपि निश्चितः कालः मया न स्मर्यते। परं यदा विद्यालये पठन्ती आसम् तत्र आयोज्यमानेषु कार्यक्रमेषु सक्रियरूपेण भागं गृह्णामि स्म। विभिन्नानां कवीनां कवितावाचने मम रुचिः आसीत्। एवं भाषण वादविवाद स्पर्धासु चापि मम सहभागिता भवति स्म। ततः प्रवृत्ति एव सम्भवतः लेखनम् आरब्धं मया। एतत्तु स्वाभाविकम् एव यत् तस्मिन् काले कविता लेखनस्य स्तरः शिशुतुल्यः एव आसीत्। कवितां कथां च लिखित्वा अहं पितरं प्रति गच्छामि स्म। तं सन्दर्श्य एव संशोधनादिकं सम्पाद्य एव मम सन्तोषः भवति स्म। एवं मम सौभाग्यमासीत् यत् मम पितृचरणाः अपि शिक्षकाः आसन्, संस्कृतस्य च विद्वांसः। तेषाम् अभिभावकत्वे, तेषां संरक्षणे, निर्देशने च मम व्यक्तित्वं निर्मितम्। अस्तु, कुलपरम्पराया कवित्वं शिक्षकत्वं च आयातमिति भवतीभिः प्रतिपादितम् अत्र। आभा महोदय, भवत्याः काव्यलेखनयात्रा सम्प्रति कथं चलति? किमस्ति भवतः काव्यानां वैशिष्ट्यं? यतोहि समेषामपि काव्यानां वैशिष्ट्यं किमपि तु भवति एव। कृपया श्रोतृजनेभ्यः तद्दृशा प्रतिपाद्यताम्। स्वाभाविकः प्रश्नः उपस्थापितः भवता। सर्वे जानन्ति एव यत् भारतीयपरिवारेषु अधुना यावत् स्त्रीणां कृते गृहस्तरे, कार्यालयस्तरे च संयोजनं दुष्करम् अस्ति। इतोपि अधिकं दायित्वनिर्वहणं तु अत्यधिकं कठिनं भवति। परं यदि अस्माकं रुचिः प्रवृत्तिश्च प्रबले भवतः तर्हि स्वरुचिं प्रवर्धयितुं मार्गाः अपि प्राप्यन्ते एव। एतादृशाः एव अवसराः मम जीवने चापि प्राप्ताः। परिवारजनानां सहयोगेन मया रुच्यनुसारं यदा कदा रचनाकार्यं क्रियते। अवश्यं रचनायाः गतेः तु मन्दैव, परम् अहं सर्वदैव श्लोकमिमं स्मरामि। विजेतव्या लङ्का चरणतरणीयो जलनिधिः, विवक्षः पौलस्त्यः रणनिधि सहायाश्च कपयः, पदातिर्मर्त्योषौ सकलमवधि त्राक्षस्कुलं, क्रियासिद्धिः सत्त्वे भवति महतां नोपकरणे। शोभनं भवतीभिः प्रतिपादितम्। आभा महोदय, यद्यपि भवती सुकवी, परं भवती लेखिकारूपेण संस्कृतनाट्यानि अन्यानि पुस्तकानि अपि विरचयति। तर्हि कानि सन्ति भवद्विरचितानि नाट्यानि उत वा पुस्तकानि? कृपया तद्विषये अपि प्रोच्यताम्। अस्मिन् कालखण्डे यत् किमपि प्रचलति, यादृशी परिस्थितिः मम हृदयं स्पृशति, याश्च घटनाः माम् उद्वेलयति, प्रायः तादृशाः एव विषयाः मम कवितायाः कथायाश्च वर्ण्याः भवन्ति। यदि विधाविषये वच्मि तर्हि अहं कवितया समं कथां, लघुनाटकं, लघुशोधनिबन्धादिकं चापि लिखामि, स्वमत्यनुसारं, स्वक्षमतानुसारं चापि। यद्यपि अहं संस्कृतस्यैव छात्रा अस्मि, तथापि कविता लेखन समये अहं केवलं वाचन प्रवाहस्योपरि अवधानं न यच्छामि, न तु छन्दसः अलङ्कारादीनाम् उपरि। कथं स्पष्टं भवतु, प्रवाहस्य चापि रक्षा भवेत् इत्येव मम मनसि भवति। अस्तु। एवं तु साहित्यं समग्रम् अपि वैश्विकं भवति, परं वैश्विकसाहित्यं भारतीयं साहित्यं तदपि संस्कृतसाहित्यं विशेषतः भिद्यते। अत्र संस्कृतसाहित्येपि वैदिकसाहित्यम् अस्ति, अर्वाचीनप्राचीनसाहित्यम् अस्ति, विविधा विविद्यते। अतः संस्कृते भक्तिकाव्यस्य विषये किमस्ति भवतीनाम् अभिमतम्? शोभनं, कोऽपि आस्तिकः जनः ईश्वरस्य स्तुतिं तु करोति, अहमपि करोमि। परं मया वसन्तपञ्चम्यां सरस्वतीपूजावसरे अवश्यमेव द्वित्राणि पद्यानि भक्तिमयानि रच्यन्ते। परम् एतदतिरिच्य भक्तिकाव्यलेखनं मम प्राथमिकतायां नास्ति। अद्यतन्यां परिस्थित्यां यत् किमपि प्रचलति तादृशेषु एव विषयेषु लेखनाय भगवती भारती मां प्रेरयति। यथा मम कथादिषु, नाटकादिषु च दिग्भ्रान्ताः युवानः
परित्यक्ताः स्त्रियः, मीटू इति साहसं दधानाः स्त्रियः, एवं प्रतिकारक्षमता सम्पन्नाः स्त्रियः, उपेक्षिताः वृद्धाः, शोषिताः बालकाः इत्यादयः भवन्ति। एवं मम साहित्ये प्रेमरसस्य अभावः दृश्यते। एवं यद्यपि शृङ्गारस्य राजविषये मम सन्देहः नास्ति, परं मम रुचिः प्रवृत्तिश्च तासु दिक्षु नास्ति। एवम् इदं मम लाघवम् अवश्यम् अस्ति, परं तदेव सत्यम् अस्ति। नैव लाघवं नास्ति, एतत्तु समसामयिकम् आधुनिकं च अस्ति इति संस्कृते नैयून्यं खलु दृग्गोचरं भवति। भवतीभिः तत् क्षेत्रमपि स्पृष्टं मीटु इत्यादिकम्, एतद् अस्माकं संस्कृतसाहित्यस्य वृद्धये कल्पेत इति अहम् इच्छामि। आचार्यवर्ये, एवं तु नवीनैः रचनाकारैः उदीयमानैः कविभिश्च साकं सम्मेलनेषु कविसङ्गोष्ठीषु भवत्याः सम्पर्कः निरन्तरं वर्तते। नवीनकवीनां लेखकानां च संस्कृतं प्रति कीदृशः दृष्टिकोणः, तेषां मेलने भवत्या कीदृशो अनुभवः, कृपया प्रतिपाद्यताम्। सत्यमुक्तं भवता। मम सम्पर्कः भवादृशैः युवरचनाकारैः सह वर्तते। सत्यमहं वच्मि, भवादृशान् कवीन् लेखकान् च दृष्ट्वा मनसि आनन्दः तु भवत्येव, सन्तोषस्य चापि अनुभवः भवति। भवादृशाः ऊर्जस्विताः, सकारात्मकाः, सृजनशीलाः रचनाकाराः संस्कृतं प्रति अकारणं विद्वेषं धारित्रीणां, कालातीतं मन्यमानानां जनानां धारणां परिवर्तयितुं शक्नुवन्ति। भवान् पुत्री विषयकं काव्यं लिखति, ऋषिराज महोदयः प्रेम काव्यं लिखति, बलराम शुक्ल परमानंद महोदय सदृशाः कवयः प्रौढ कवितां लिखन्ति, अन्ये चापि अनेके सन्ति, यान् दृष्ट्वा कोऽपि संस्कृत समुपासकः नितरां प्रसन्नः सन्तुष्टः च भवति। भवतां कृते मम शुभकामना। धन्यवादः। भवत्यै मत्कृते शुभाकाङ्क्षा प्रकटिता। अत्र अहं प्रष्टुमिच्छामि, महोदये, संस्कृतकवयित्रीत्वेन कदा कानि कानि च समाह्वानानि भवत्या सम्मुखीक्रियन्ते, कथं च समाह्वानानि समाधीयन्ते? समाह्वानानि तु जीवनस्य प्रत्येकस्मिन् क्षेत्रे भवन्ति, परम् अहं सनिश्चयं ब्रवीमि यत् कस्मिन् अपि मञ्चे अहं स्त्रीत्वेन कमपि विभेदिकां भित्तिं नानुभवम्। तर्हि एतत्तु मत्कृते सौभाग्यस्य अवसरः। अस्तु महोदय, अहं ज्ञातुमिच्छामि यत् वर्तमानकाले भवती केषु साहित्यिक अनुष्ठानेषु, कासु सारस्वतसाधनासु च दत्तावधाना वर्तते। यतोहि भवतीभिः स्वयमेव प्रतिपादितं यत् महिलात्वेन गृहकार्यं भवति, ततः कवित्वेन लेखनमपि भवति। तर्हि कीदृशं लेखनं सम्प्रति भवत्याः प्रचलति, तद्विषये प्रोच्यताम्। बहु सम्यक् प्रश्नः। अहं देहल्याम् आयोज्यमानेषु संस्कृतस्य अधिसंख्यकेषु कार्यक्रमेषु गच्छामि। एषा सहभागिता वक्तृरूपेण अपि भवति, श्रोतृरूपेण चापि। एवं परम् इतोपि अधिकं मम अवधानं भवति अस्मदीयाः छात्राः कथं संस्कृतं पठन्तु, स्पर्धासु भागं गृह्णन्तु, संस्कृतं पठित्वा जीविकोपार्जनस्य अवसरं प्राप्नुवन्तु, संस्कृतं पठित्वा आत्मनः गौरवान्वितान् अनुभवन्तु। एतस्मिन् दिशि प्रयासः भवतु। यतोऽहं स्वयं एका शिक्षिका, अतः मम प्राथमिकतायाम् एतादृशाः विषयाः प्रमुखाः भवन्ति। लेखनक्रमे अहं हिन्दीभाषया अपि लिखामि, संस्कृतभाषया तु लिखाम्येव। मैथिली मम मातृभाषा वर्तते, अहं मैथिलीभाषया अपि काव्यं कथादिकं करोमि। एवम् अस्तु। आभाजावर्ये, भवती सुकवी, अत्र कवितां श्रवणेन विना अस्माकं खलु का गति। अतः वयमिच्छामः यत् अस्माकं श्रोतृजनाः भवतीनां काव्यरसेन आप्लाविताः भवन्तु, किमपि तावत् नूतनं नवीनं श्राव्यताम्। अवश्यम्। अधुना सर्वे अयोध्यायां राममन्दिरः निर्मितः अस्ति। अस्मिन् अवसरे प्रसन्नाः सन्ति। तदुपरि एव एकां कवितां प्रस्तौमि, कवितांशं प्रस्तौमि, कवितां न। स्वागतम्। रघुकुल नन्दन राम। स्वागतम्। हे रघुकुल नन्दन राम, हे रघुकुल नन्दन राम, पावनः दिवसोऽयं मुदिताश्च समे, अति धन्यमिदं नगरं, धन्योऽयं समयः, जय ध्वनिरस्ति भवे। तव भूमिरियं प्रियसुत विरहे आर्ता बहुदिनतो अस्ति प्रभो, मारीचे ताड़का रावणादि संहृति लक्ष्यं महदस्ति विभु। जानामि गृहं नो ते भीष्टं, भक्तानां हृदये तव वसतिः, अखिले विश्वे निखिले च कणे, निःसंशयमस्ति तव व्याप्तिः। नहि दम्भः रचयामो भवनं, नहि दम्भः रचयामो भवनं, भवतां कृते न च सामर्थ्यं,
भावोऽस्ति परं शबरी मातुः किञ्चित् नूनं मम कर्तव्यम्। धर्मः कः धारयितुं योग्यः बाल्येऽपि वयसि तव व्यवहारे गुरुपितृवचः त्वं ब्रह्मवचः मत्वा विचरसि राघव विपिने। गुरुपितृवचः त्वं ब्रह्मवचः मत्वा विचरसि राघव विपिने। अतीव शोभनं। वस्तुतः इयं कविता समसामयिकी प्रासङ्गिकी च वर्तत। भवत्यै धन्यवादाः। धन्यवादाः। अहो ज्ञानप्रदं साक्षात्कारं मनोहरं कवितापाठं च श्रुत्वा तु अस्माभिः कुत्रचित् लुप्ताः। चिन्ता मास्तु, एतदेव तु अग्रिमप्रभागस्य कार्यमेव अस्ति, यत् अस्मिन् ज्ञानसागरे दिग्भ्रमितानां दिग्दर्शनमेव। तर्हि आवाहयामि पुरुषोत्तमशर्मणं यत् शीघ्रमेव संस्कृतदिग्दर्शनं करोतु इति। सोमवासरे दीनदयालोपाध्याय गोरखपुर विश्वविद्यालये महर्षि सांदीपनि राष्ट्रीय वेद विद्या प्रतिष्ठानेन प्रायोजिता अखिल भारतीया वैदिक संगोष्ठी समायोजिता, यत्र वेदार्थानुशीलने शास्त्राणां प्रायोजनीयता इति विषये विचारविमर्शो अभवत्। उत्तरप्रदेशस्य गोरखपुरस्थे बापू स्नातकोत्तर महाविद्यालये बुधवासरे राष्ट्रीया कार्यशाला आयोजिता, यत्र सरलमानक संस्कृतम् इति विषये परिचर्चा सञ्जाता। दिल्लीस्थे केन्द्रीय संस्कृत विश्वविद्यालये प्रथमो दीक्षान्त समारोहः शीघ्रम् आयोजयिष्यते। समारोहे प्रतिभागाय विद्यार्थिनाम् आवेदनम् आमन्त्रितम्। धन्यवादः दिग्दर्शनाय पुरुषोत्तम शर्मणे। अरे बालाः, भवन्तः कुत्र गच्छन्ति? तिष्ठन्तु अधुना। अधुनैव तु आगतः भवतां प्रिय बालवल्लरी प्रभागः, यो हि प्रस्तौष्यति बालानां प्रिया कोमलकण्ठिका साधना शर्मा। बालाः, कथं सन्ति भवन्तः? अद्य अहम् एकां प्रहेलिकां पृच्छामि, उत्तरं भवन्तः प्रयच्छन्तु। किम् इच्छति नरः काश्यां? भूपानां को रणिहितः? को वन्द्यः सर्वदेवानां? दीयताम् एकम् उत्तरम्। प्रयच्छतु। पुनः भवन्तः चिन्तयन्तु। नरः काश्यां किमिच्छति? सत्यं मृत्युमिच्छति। भूपानां रणे कः हितः? अर्थात् राज्ञां युद्धे किं हिताय भवति? सत्यं जयः। कः सर्वदेवानां वन्द्यः? उभयं मिलित्वा उत्तरम् अस्ति मृत्युञ्जयः। अतः एकम् उत्तरमस्ति मृत्युञ्जयः। धन्यवादः साधनायै। अरे किमिदम्? अधुना तु वयम् अन्तिमप्रभागं प्रति समागताः। अरे अब क्या करें? अहो क्षम्यताम्, संस्कृतकार्यक्रमोऽयं, संस्कृते वदामि। अरे अधुना किं कुर्मः? किमपि अधिगतं वा? नाधिगतं तर्हि चिन्ता मास्तु। एतादृशानां विभिन्नभाषिकवाक्यानां सङ्कलनं कृत्वा एकं भारतं श्रेष्ठभारतम् इत्युपक्रमस्य निर्माणं करोति अस्मदीय सहयोगिनी मुदिता वेतालः। तर्हि शृण्मः तावत्। प्रथमं वाक्यमस्ति, महाभारतग्रन्थः भारतस्य एकः प्रमुखः काव्यग्रन्थः अस्ति। पहला वाक्य है, महाभारत भारत का एक प्रमुख काव्य ग्रंथ है। सिंधी में महाभारत भारत जो मुख्य काव्य ग्रंथ आहे। द्वितीयं वाक्यमस्ति, अयं ग्रन्थः हिंदू धर्मे पंचम वेद रूपेण प्रसिद्धः अस्ति। दूसरा वाक्य है, इस ग्रंथ को हिंदू धर्म में पंचम वेद माना जाता है। सिंधी में हिन ग्रंथ खे हिंदू धर्म में पंचम वेद में मन्यो वेंदो आहे। तृतीयं वाक्यमस्ति, महाभारते प्रायः 10,000 श्लोकाः सन्ति। तीसरा वाक्य है, महाभारत में लगभग 1,10,000 श्लोक हैं। सिंधी में महाभारत में लगभग 1,10,000 श्लोक आहे। धन्यवादाः। बान्धवाः, एतत् किं जातम्? वार्तालापावधौ समयाभावः जातः। अवगतः एव न मया। घटिका सूच्यते, अधुना तु गमनवेला। तावत् कार्यक्रमस्यास्य अवसानं क्रियते मया। भवन्तः सर्वे स्वीयविचाराः प्रतिपुष्टिप्रक्रिया अस्मभ्यं प्रेषयितुं शक्नुवन्ति। अस्माकं ईमेल सङ्केतो वर्तते
संस्कृतसाप्ताहिकी@gmail.com। तावद्भवन्तः पुनीतत्रिपाठिनं गमनम् आज्ञापयन्तु। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।